सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं स्काट्लेण्ड् देशे एडिम्बरानगरे जार्ज् ड्रुमण्डः इति कश्चन दण्डाधिकारी आसीत्। सः प्रतिदिनं प्रातःकाले वायुविहारार्थं नगरात् बहिः सञ्चरति स्म। एकस्मिन् दिने ड्रुमण्डः वायुविहारं समाप्य आगच्छन् आसीत्। तदा मार्गे आगच्छन्तः 4 जनाः तेन दृष्टाः। ते शवपेटिकां शिरसि ऊढवन्तः आसन्। एषा शवयात्रा इति ड्रुमण्डः ज्ञातवान्, परन्तु पेटिकां परितः तान् 4 जनान् विहाय अन्ये केऽपि न आसन्। अतः आश्चर्यचकितः ड्रुमण्डः तत्रैव स्थितवान्। वाहकाः यदा समीपम् आगतवन्तः तदा सः तान् पृष्टवान्, कः एषः, कदा मृतः, एतस्य बान्धवाः मित्राणि वा न सन्ति किम् इति। तदा ते उक्तवन्तः यत् महाभाग, अस्मिन् नगरे दरिद्राणां कृते एव एकः प्रदेशः कल्पितः अस्ति। तत्र वयं वसामः। तत्रत्यः एषः अद्य मृतः। एतस्य बान्धवाः स्नेहिताः वा न सन्ति। वयं तु एषः अस्माकं बन्धुः इति मत्वा शवसंस्कारार्थं प्रस्थितवन्तः स्मः इति। तेषां वचनं श्रुत्वा ड्रुमण्डः सन्तोषम् अनुभूतवान्। अहमपि दरिद्राणां सेवां करोमि इति विचिन्त्य उक्तवान्, अहमपि भवद्भिः साकम् आगच्छामि, चलन्तु भवन्तः इति। किञ्चित् दूरं यदा गतवन्तः तदा ड्रुमण्डस्य केचन स्नेहिताः मिलितवन्तः। ते एतत् किम् इति तं पृष्टवन्तः। तदा ड्रुमण्डः उक्तवान्, कश्चन दरिद्रः एषः, एतस्य बान्धवाः स्नेहिताः वा न सन्ति। एतस्य शवसंस्कारार्थं प्रस्थितः अस्मि इति। ड्रुमण्डस्य वचनैः प्रभाविताः ते सर्वेपि जनाः तम् अनुसृतवन्तः। एषा वार्ता सर्वत्र प्रसृता। सर्वे आश्चर्यचकिताः अभवन् यत् दण्डाधिकारी कस्यचित् दरिद्रस्य शवसंस्कारार्थं मित्रैः सह श्मशानं प्रति गच्छन् अस्ति इति। ततः ते सर्वे अहमहमिकया धावन्तः शवयात्रायां सहभागिनः अभवन्। यदा शवपेटिका श्मशानं प्राप्ता तदा महान् जनसम्मर्दः एव तत्र आसीत्। यथाविधि शवसंस्कारः समाप्तः। ड्रुमण्डः जनान् उद्दिश्य, भोः महाजनाः, अद्य अस्माभिः समाजसेवा सम्यक् कृता। यतः एतद् ईश्वरस्य प्रीतिपात्रं कार्यमस्ति। किन्तु इतोपि किञ्चित् कार्यम् अस्माभिः करणीयम् अस्ति। मृतस्य भार्यायाः जीवननिर्वहणार्थम् अस्माभिः धनसाहाय्यं करणीयम्। ये स्वप्रेरणया धनं दातुम् इच्छन्ति ते तत् अत्र स्थापयन्तु इति वदन् स्वस्य शिरस्त्रं प्रसारितवान्। तस्मिन् प्रथमं स्वयमेव धनं स्थापितवान्। जनाः अहमहमिकया आगत्य यथाशक्ति धनं स्थापितवन्तः। शिरस्त्रं धनेन पूर्णम् अभवत्। ड्रुमण्डः सङ्गृहीतं सर्वं धनं वस्त्रेण बद्ध्वा सर्वेभ्यः धन्यवादान् समर्पितवान्। ततः एतद्धनं मृतस्य पत्नी दातुम् अहं गच्छामि इति उक्तवान्। जनाः सर्वे तम् अनुसृतवन्तः। मृतस्य पत्न्यै तद्धनं यच्छन् ड्रुमण्डः उक्तवान्, एतद्धनं महाजनैः औदार्येण दत्तमस्ति इति। एतत्सर्वं दृष्ट्वा किं कर्तव्यमूढा सा किमपि वक्तुम् अशक्ता अश्रूणि मोचयन्ती कृतज्ञतां सूचितवती।